श्री हरि नमः शरण शरण नमः शरण नमः। जय जानिका स्मरण जय जय राम राम। இப்போ ஸ்ரீராம பட்டாபிஷேகம் படிக்கலாம். சிரசஞ்சலி மாதாய கைகையானந்தவர்த்தனः பபாஷி பரதோ ஜஷ்டம ராம சத்யபராக்கிரம பூஜிதா பாமிகா மாதா தத்தம் ராஜ்யமிதம் மம ததா मे पुनस्तुभ्यं यदा त्वमदता मम धर्मैकाग्येन नस्तां वृषभेन बलियसा किशोरीव गुरुं वरमण बोढुम् अहम् उत्सहे वारिवेगेन महता भिन्नस्य त्रिपक्षरन् निर्बन्धनमिदं वन्देः राज्यचित्रम् असम्प्रदम् कदिम कर इव स्वस्य हंसस्यैव च वायसः तान् वेदमुत्सहे रामः तपमार्गपर्यन्तम् यदा चारो विदहो पक्षो जातश्चान्तर्निवेशने महंस सुदुरारोहो महास्कन्द प्रशाकवान् सेद्यत् पुष्पितः पत्पान्न बलानिः प्रदर्शयन् तस्य नानुभवेत् तत्तम यस्य हेतुः न यस्य हेतुः सरोप्यते एषो महाबाहो त्वमर्थव्यत्तमर्हसि यत्यस्मान् मणिजन्त्रः त्वं भक्तान् प्रत्यान्न साधुभिः जगदत्याभिषक्तमत्वाम् अनुपश्यत् सर्वतः प्रतपन्तम इवादित्यम मध्याह्नः तीर्थतेजसम वीर्यसङ्गादनिर्घोषः काञ्चनोपुरनिस्मरः मधुरैर्गीते सप्तश्चः प्रतिबुद्ध्यास्म राघव यावदावत्तदे चक्रं यावदिच्छ वसन्तरः तावत्त्वमिह सर्पस्य स्वामित्वम् अनुवर्तय अर्धस्य वशसत्त्व रामपरपुरं जः तदेति प्रतिचक्रः निशसादासने शुभे अधसत्वक्नवचनान् निपुणा स्पर्शवर्तकाः सुखहस्तः सुशिक्राश्च राघवं पर्युपासत पूर्वं तु परदेः श्राद्धे परलक्ष्मणे च महाबलेः सुग्रीवे वानरेन्द्रे च अक्षसेन्द्रे विभीषणे विशोधितजलः स्नातचित्रमाल्याणुलेबणः महर्षवसनो रामस्य तस्तव तत्र श्रियाज्वलन् प्रतिकर्मच्च रामस्य कारयामास्य विद्यमान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्तनः प्रतिकर्मच्च सीतायाः सर्वदशरथस्त्रियः आत्मनश्च तथा सर्वमणस्विन्यो मनोहरम् तदा वानरपत्नीनां सर्वासां एव शोभनं चकार यत्नात् कौसल्या प्रहृष्टा पुत्रकुलारसा तदा शत्रुघ्नवसन वचनात् सुमन्त्रनाम सारथिः योजयित्वा अभिषक्तां तदं सर्वाङ्गशोभनम् अर्कमण्डलसङ्घासम दिव्यं दृष्ट्वा तदत्तमम् आरुरोह महाबाहो रामसत्यपराक्रमः सुग्रीवहनुमश्चैव महेन्द्रशतशत्युति साधहोतिथ्यनिवेद वस्त्रैर्जक्पदहो शुभकुण्डलौ वराभरणसम्पन्ना ययुस्तः शुभकुण्डलः सुग्रीवपत्यः सीता च तृष्टमनखरमुत्सुकाः अयोध्यायां तु सचिवा दशरथस्कृत्ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत् अशोकविषयश्चैव सुमन्त्रश्चैव सङ्कतः मन्त्रज्ञं सामवृत्यर्थं नगरस्य च सर्वं एवाभिषेकार्थं तयार्हस्य सममहात्मनः कर्तुमर्हसि रामस्य यज्ञं मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दस्यत्व पुरोहितं नगराणि निर्जयस्तोर्णं रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षरथमिन्त्र इमाणकः पैहो रथमास्ताय रामो रघुरमुत्तमं चक्रः भरतो रश्मिन् शत्रुष्णछत्रमादते लक्ष्मणो गजनं तस्य मूर्तिं संवर्ज्य विजयत् सेदं च बालभजनं चक्रः भरतस्थितः अबलमचन्द्रसङ्कासं राक्षसेन्द्रो विभीषणः ऋषिसङ्घस्य तथा द्वाशे देवश्च समरुद्गणैः स्तूयमाणस्य रामस्य शुश्रवे मधुरत्मनि तदशत्रुञ्जयं नाम कुञ्जलं पर्वतोपम आरुरोह महादेजः सुग्रीवः वृषभः नवनागसहस्राणि ययुरास्ताय वाडलः मानुषं व्यक्तिहं कृतः सर्वाभरणभूषितः शङ्खशब्दप्रणादश्च चुन्दीवीनां च निष्फलैः प्रयुः पुरुषव्याप्रस्तां परिम हर्म्यमालिनीम् अतुशस्ते समाज्ञान्तं राघवं सपुरस्तरं वराजमानं वपुषः हृदयनादिरथं तदा देवत्यगित्वा कागस्तं रामेण प्रतिनन्दितः अनुजग्मुरे महात्मानं पात्रभिः परिपालितम् अमर्त्यब्रह्मणश्चैव अतः प्रकृतिभिर्वृतः श्रियः विरुरुचे रामः नक्षत्रैव चन्द्रमः स पुरोगामिभिस्तुजैस्तालस्वस्तिकबाणिभिः प्रव्याहृद्भिर्मुदितैर् मङ्गलानि ययो कृतः अक्षतमुजातरूपं च गावः कन्यास्ततः जजाः नारः मोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामसुग्रीवः प्रभवं चाण्डात्मजे पाणरं च तत्कर्मः रक्षसानं च तत्फलम् विभीषणस्य संयोगम् आचचक्षेश्च मन्त्रिणां मन्दिरं सत्पातो विस्मयं जग्मुर् अयोध्यापुरवासिनः प्रतिमानेदम् आख्याय रामबाणरसम्प्रतः हृष्टपुष्टजनाकीर्णम् अयोध्यां प्रविवेशः तदस्यक्षयन् पौराहं तिदिमानेदत्ताख्याय रामबाणरसम्प्रतः तिदिमानेदत्ताख्याय रामबाणरसम्प्रतः हृष्टपुष्टजनाकीर्णम् अयोध्यां प्रविवेशः तद
अप्चित्सयन् पौरा पदागास्ते गृहे गृहे ऐष्पाघात्य शतम रम्यम् आससाद पितुर्गृहम् अदा प्रवृत्त राजपुत्रः प्रारदम धर्मिणं वरम् अर्थोपहितिकः पाशा मधुरम रघुनन्दनः पितुर्भवनमा सत्य प्रविश्य च महात्मनः कौसल्यं च सुमित्रं च कैकेयीम् अभिवादय तच्च मद्भवनं श्रेष्ठं सा अशोकपणिगं महत् मुक्ता वैद्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तत्पठनं सत्त्वा वरदः सत्यवक्रमः पाणव गृहीत्वा सुग्रीवं प्रविवेश समारयन् ततस्तैलप्रदीपंश्च पर्यङ्गस्तरणानि च गृहीत्वा पिविषः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातजः सुग्रीवं राघवाणजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् बाणयन्त्राणं चतुर्नमः गणान् तदुः क्षिप्रं च सुग्रीवः सर्वरत्नविभूषितान् तदा प्रत्युष समये चतुर्नमः साहरं वसाम पूर्णगणैः प्रदीक्षत्वं तथा कुरुत बाणरः एवमुक्ता महात्मानो वारुणभवः उत्पेदकगणं शीघ्रं करडानिलशीघ्रगाः साम्बवांश्च सुषेणश्च वेकतश्च बाणरः ऋषभश्चैव कलशान् जलपूर्णान् अदानयन् अधिशतनं पञ्चाणं जलं कुम्भेश चाहरन् पूर्वार्धे समुद्रार्धे कलशं जलपूर्णम् अदानयत् सुषेण सत्त्वसम्पन्नः सर्वतत्त्वविभूषितं ऋषभः दक्षिणात् द्वयम् आजहार महार्णवात् रक्तचन्दनशाखाभिः संवृतं काञ्चनं गडं कवयः पश्चिमात् द्वयम् आजहार महार्णवात् रक्तकुम्भेण मखदः सेदं मारुतविक्रमः उत्तरास्तः जलं शीघ्रं गरुडानिलविक्रमः आजहार च स धर्मात्मा नर सर्वगुणान्वितः ततस्तेर्वाणरश्रेष्ठिर्वाणिदं श्रेष्ठे दज्जलम् अभिषेकाय रामस्य शत्रुघ्न सचिवैः सह पुरोहिताय रोषष्ठाय सुहृद्यश्च न्यवेदयत् तदसपयदः वृत्तो वसिष्ठ ब्राह्मणैः सह रामं सत्यमयः पीडे सकसेदमन्यवेशयत् वसिष्ठः वामदेवश्च जाबालि तत् काश्यपः कात्यायनः सुयज्ञश्च गौतमः विजयास्तदा अप्यसिञ्चनं नरव्याक्रं प्रसन्नेन सुकन्तनः सलिलेनः सह साक्षं वसवो वासवं यदा तद्व्यक्तिर्ब्राह्मणैः पूर्वं अन्याभिर्मन्त्रिभिस्तदा वेदश्चैवाप्यसिञ्चस्ते संहृष्टा सनैगमैः सर्वऋषिः रसे दैवदिरः नवसे स्तुतिः चतुर्भिः लोकपालश्च सर्वै देवश्च सङ्गतिः ब्राह्मणनिर्मितं पूर्वं किरीटं रत्नस्वपदम् अभिषिक्तः पुरा ज्ञेनः मामनस्तम दीप्तदर्शम तस्यान्वपाय राजनः क्रमात्येन अभिषेचित सभायं हेमकृत्तायं स्वपितायं महाजनैः रत्नानाविधैश्चैव चित्रिदायं सुस्वपणिः नानारत्नमये पीठे कल्पयित्वा तदा विधि गिरिडेन ततः पश्चात् वसिष्ठेन महात्मनः ऋतुभिर्भूषणश्चैव समयोक्ष्यते राघवः छत्रं तु तस्य चक्रः शत्रुघ्नं पाण्डुरं शुभं स्वेदं च बाणव्यजनं सुग्रीव वाणरेश्वरः आवरं चन्द्रशङ्कासं राक्षसेन्द्रविभीषणः मालं ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ततो वासुदेवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ततो शक्रप्रचोदितः प्रजिगुर्देवगन्धर्वः नन्दुश्चाप्सरो गणाः अभिषेके ततर्हस्य तथा रामस्य धीमतः बमुहे सस्यपतिः चैव फलवन्तश्च पादपः कान्तवन्तिश्च पुष्पाणिः पपुः राघवोत्सवे सकर्षसदमस्पादां धेनुं च गवां तदा तदो तदमवृषान् पूर्वं विजयप्यमणुजशभः 30 कोटि हिरण्यश्च ब्राह्मणेभ्यो तदो पुनः नानाभरणवस्त्राणि महार्काणि च राघवः अर्करश्मि प्रतीकाशं प्राञ्चलिं मणिविग्रहां सुग्रीवाय सजं दिव्यं पायचन्न मणुजशभः वैदुर्यमणिचित्ते च चन्द्ररश्मि विभूषिते पाणिपुत्राय तुलिमान् अङ्गदाय अङ्गदे तद् मणिप्रबलज्येष्ठं च मुक्ताहारमणुत्तमं सीताय प्रदः रामश्चन्द्ररश्मिं समप्रभम् अरज वासिषे दिव्यः शुभान्याभरणानि च अपेक्षमाणा वैदेहि प्रदो वायुसूनवेः अवमुच्यात्मनः खण्डात्हारं जनकनन्दिनी अपेक्षित हरिण सर्वाणि वात्पार्तारं च मुहुर्मुहुः तामि इंगितक्त्यः संप्रेक्ष्य पपाशे जनकात्मजाम् तदेहि सुभगे हारमस्य दृष्टासि भामिनि धैर्य तदैर्यशो दाक्ष्यं सामर्थ्यं विनयो अयः पौरुषं विक्रमः बुद्धिर्यस्मिन् यदानि विनत्यतः ततो सह वायुपुत्राय तं हारम् असिदेक्षणा हनुमस्तेन हारेण शुचिपे बाणरसपः चन्द्रांश चय गौरेण श्वेताप्रेण यदाचलः ततो त्रिपदमैन्ताप्त्यां नीलाय च वरन्दभः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुदादिपः सर्वमानरवत्तश्च ये चन्द्रः वानरेश्वरः वासुभिर्भूषणश्चैव यथार्थं प्रतिपूजितः विभीषणाथः सुग्रीवः हनुमान् रामभवस्तदा सर्वे वानरमुख्याश्च रामेण कृष्णकर्मणा यथार्थं पूजिताः सर्वे कामैः सत्यश्च पुष्कलैः तदुष्टमनसः सर्वे जग्मुदेव
यदा कदम नत्वा सर्वे महात्मानं तदस्ते ब्रह्मर्षभः विशिष्टपात्यवेन्द्रेण निष्कृन्दाम् आप्त्युपागमुन्ने सुग्रीवाणदश्च दृष्ट्वा रामविशेषणं भोजश्चैव रामेण कृष्णन्दं प्राविशत् पुरीं विभीषणापि धर्मात्मा सकतैर्नैरदर्शवैः लब्धः कुलधनं राजालङ्गां प्रायात् विभीषणः स राज्यमखिलं शासन् निहतारिर्महाशः राघवः परमोदारो रराजपरया मुदा उवाच लक्ष्मणं रामः धर्मवत्सलः आदिष्टधर्मक्तं मया सखे मां तां पूर्वदाचार्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृता यादां यवराज्ये दुरमुत्पहस्व सर्वात्मना पद्यनुनीयमाणो यदा न सौमित्रे विवैर्योगं नियुज्यमानो अभिच यवराज्ये तदो अप्यसिञ्चत् वरदं महात्मा पौण्डरीकाश्वमेत अप्याम वाजपेयेन वचा सुकृत्य अन्यश्च विविधैर्जप्ते ऐजत्य पार्थिपात्मजः राज्यं दशसहस्राणि प्राप्य वर्षाणि जागवः सदा स्वमेधान् आजह्रे सदा स्मरणपूरिदक्षिणान् आजानुलम्बबाहुस्य महास्कन्द तदा भवान् लक्ष्मणानुचरः रामः पृथिवीम् अन्वपालयत् रागपश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजहे बहुविधैर्यक्तिः स सुहृत्यादिपन्तभिः स पर्यदेवन् विधवा न च व्यालकृतं न पर्यदेवन् विधवा न च व्यालकृतं वयं न व्याधिजं वयं भावि रामे राज्यं प्रशासति यद्दस्युरभवद्लोको नाणतः कञ्चित् अस्पृशत् न च स्पः कृत्वा बालानां वेदकार्याणि कुर्वते सर्वं मुदितं एवासीत् सर्वधर्मपराभवत् रामं एवानुपश्यन्तो नाप्यहिंसन् परस्परम् असंवर्ष सकर्षाणि तदा पुत्र सकर्षिणः रामया विशोकाश्च रामे राज्यं प्रशासति रामेति प्रजानाम् अभवन् कदा सामबोधं जगत्तपुत्र रामे राज्यं प्रशासति रामेति प्रजानाम् अभवन् कदा रामबोधं जगत्तपुत्र रामे राज्यं प्रशासति रामेति प्रजानाम् अभवत् कदा रामबोधं जगत्तपुत्र रामे राज्यं प्रशासति रामेति प्रजानाम् अभवन् कदा रामबोधं जगत्तपुत्र रामे राज्यं प्रशासति नित्यपुष्प नित्यबलास्तरवः स्कन्दविस्तृतः नित्यपुष्प नित्यबलास्तरवः स्कन्दविस्तृताः काले कश्चिच्च पर्जन्यः सुखस्पर्शश्च मार्दः ब्राह्मणक्षत्रियो वैश्यः श्रोत्रलोभविवर्जितः स्वकर्मसु पर्वन्तन्ते दुष्टास्पैरेव कर्मभिः आसन् प्रजाधर्मरथः रामे शासति तां ददः सर्वे लक्षणसम्पन्नः सर्वे धर्मपरायणः दशवर्षसकर्षाणि दशवर्षशतानि च प्रातृभिः सहितश्रीमान् रामो राज्यम् अवारयत् तन्यं यशस्विमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वाशं पुरा वाल्मीकिना कृतं य पठित शृणुयाल्लोके नरपापात् विमुच्यते पुत्रकामस्तु पुत्राणभिः धनकामो धनानि च लभते मनुष्यलोके श्रुत्वा रामभिषेचनं बहिं विजयते राजः रिपुंश्चाप्यधितिष्ठति राघवेन यदा माधवसुमित्रलक्ष्मणेन च वर्धने च कैकेयी जीवपुत्र सदा स्त्रियः भविष्यन्ति सदानन्तः पुत्रपौत्रसमन्वितः सत्तः रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं शैवः सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आश्रम वाल्मीकिना कृतं शतदानजितक्रोधो दुर्गानि अधितरत्यसौ समागमं प्रवासं शान्ते लभते चापि पान्तभिः प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुरा सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च साम्यन्ति गृहे तिष्ठन्ति यस्य विजयेते महिं राजा प्रवासे स्वस्तिमान् भजेत् श्रियो रजस्पलः श्रुत्वा पुत्रान् सूर्योरुत्तमान् भोज्यंश्च पडेश्चैमम् इतिहासं पुरातनं सर्वपापैः प्रमुच्येत तीर्घमायुरवाप्नुयात् प्रणम्य शिरसा दैत्यं श्रोतव्यं क्षत्रियैर्ध्वजात् ऐश्वर्यपुत्रलाभश्च भविष्यति न संशयः रामायणमिदं सृष्टं शृण्वतः पठतः सदा रामायणमिदं सृष्टं शृण्वतः पठतः सदा प्रीयते सदं रामः सहि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिनारायणप्रभुः साक्षात् रामो मृगश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृत्तिं धनधान्यवृत्तिं श्रेयश्च मुख्यः सुखमुत्तमं च कुटुम्बवृत्तिधनान्यवृत्तिं श्रेयश्च मुख्यः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महात्मं प्राप्नोति सर्वं भुवि छात्रचित्ते
कुटुंब वृत्तिं दादान्य वृत्तिं स्त्रियश्च मुख्याः सुगमोत्तमं च तत्त्वा शुभं काव्यमिदं महात्मं प्राप्नोति सर्वं भविष्यात्तसिद्धिं आयुष्यम् आरोग्यकरं यशस्यं सौप्राप्तकं बुद्धिकरं शुभं च श्रोतव्यं वेदन नियमेन सद्भिर् आख्यानं ओजस्कर वृत्तिकामः एवं वेदत्तु पुरावृत्तम् आख्यानं पत्रवस्तुवः प्रव्याहरद तत्सप्तं बलं विष्णुः प्रवर्तताम देवास्य सर्वे दृश्यन्ते देवास्य सर्वे दृश्यन्ते ग्रहणात् श्रवणात् तदा रामायणस्य श्रवणात् दृश्यन्ते पितरस्तदा भक्तरामस्य ये च मम संविदां ऋषिणा कृतां लेखयन्ति च नरास्तेषां वासस्त्रीविष्टवे युद्धकाण्डे रामपट्टाभिषेको नाम 31 सर्गः। श्री हरे नमः। श्रीमद् वाल्मीकि रामायणे बालकाण्डे अथ प्रथमः सर्गः। दभस्वाध्याय ओम दभस्वाध्याय निरतं दभस्वी वाक्पीताम्बरं नारदं परिव्रच्छ वाल्मीकिमुनिपुङ्गवं। श्री हरे नमः। श्री हरे नमः। श्री हरे नमः। जय जानिकान्तस्मरणं जय जय राम राम। இதோட பூர்த்தி பண்ணிப்போம். ராம பட்டாபிஷேக சர்க்கத்தோடு இப்போ பூர்த்தி பண்ணிக்கலாம். ராம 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 இப்போ தியான ஸ்லோகம் சொல்லி பூர்த்தி பண்ணிக்கலாம். ராம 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 स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमहिषः गोब्राह्मणेभ्यः सोमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु। काले वर्षदुपर्यः पर्जन्यः पृथिवी शस्यशालिनी देशोऽयं सौरहितो ब्राह्मणः सन्तु निर्भयाः अपुत्रः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अदनः सदनः सन्तु जीवन्तु शरदं शरदं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा सयादिह ब्रह्मणः स्थानं ब्रह्मणा पूज्यते सदा। रामाय रामपुत्राय रामचन्द्राय वेदस्य रघुनाथाय नाथाय सीताय पतये नमः। यन्मंगलं सकल साक्षी सर्वदेव नमस्कृते यत्र नास्ति समभूत तद्दे भवदमंगलम मंगलम कौशलेन्द्राय महनीय गुणात्मने चक्रवर्ती धनुजाय सार्वभौमाय मंगलम यन्मंगलं सुवर्णस्य बेरदा कल्पयेत् पुरा अमृतं प्राप्तियानस्य तद्दे भवदमंगलम अमृतोत्पादने दैत्यान्कुनदो वज्रतस्य यत् अदितिर्मंगलं प्रातः तद्दे बौद्धमंगलम त्रिविक्रमान् प्रकृतिमद विष्णुरमिततेजसः यदासिन्मंगलं राम तद्दे बौद्धमंगलम तदवः सागरात्वेव दिपेदालोकात् दिशश्चते मंगलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीरामार्पणमस्तु। राम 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 सीतापदे राम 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 श्री राम नाम संकीर्तन की जय। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरणम जय जय राम राम हर नम पार्वतीपति हर महादेव। सिद्धिविनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सकल साधुमल की जय। श्रीमद् वाल्मीकि रामायण की जय। श्री वाल्मीकि भगवान की जय। आंजनेय स्वामी की जय। सकल साधुमल की जय। आंजनेय स्वामी की जय। सीतापति राम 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 श्याम राम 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 இதோட பூர்த்தி பண்ணிப்போம். நல்லபடியாக சுந்தரகாண்டம் பாராயணம் பூர்த்தி அடைஞ்சிது. சுந்தரகாண்டத்தோட யுத்தகாண்டத்தில் பட்டாபிஷேகத்தோடு இப்போ பூர்த்தி பண்ணிப்போம். ராம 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 ராம